विपरीतार्थक विलोम शब्दा एंटोनिम्स इन संस्कृत। हेलो एवरीवन, टुडे वी विल लर्न संस्कृत एंटोनिम्स व्हिच आर वेरी यूजफुल फॉर एनी एग्जाम। इन संस्कृत एंटोनिम्स आर कॉल्ड एज विपरीतार्थक शब्दा। लेट अस बिगिन। दिवा, निशा, समर्थः, असमर्थः, शीघ्रं, मंदं, जननी, जनाकः, गुणाः, अवगुणः, प्रियाः, अप्रियाः, सत्यम्, असत्यम्, प्राचीनः, नूतनः, मित्रम्, शत्रुः, अमृतम्, विषम्, स्वस्थः, अस्वस्थः, प्रकाशः, तमः, जीवनम्, मरणम्, कार्यम्, अकार्यम्, सुखम्, दुखम्, कल्याणम्, अकल्याणंग, सुलभाः, दुर्लभाः, शिक्षितः, अशिक्षितः, सदुपयोग, दुरुपयोग, न्यायः, अन्यायः, मधुरः, कटुः, सरसः, नीरसः, धनी, निर्धनः, साक्षरः, निरक्षरः, उपरि, आधा, चिरम्, अचिरम्, दूरम्, निकटं, चलाः, अचलाः, कृष्ण, श्वेताः, दिवासाः, रात्रि, धन्यवाद। Thank you for watching. Please like and subscribe my channel, and do not forget to hit the bell icon to stay updated. Your comments and suggestions are valuable to us.